रमा जाने जाने यदिह तव भक्तेषु विभवो न सद्यः सम्पद्यः तदिह मदकृत्वा दशमिनां प्रशान्तिं कृत्वैव प्रदिशसि ततः काममखिलं प्रशान्तेषु क्षिप्रं न खलु भवदीयेच्युति कदा सत्यप्रसादरुषितान् विधिशङ्करादीन् केचिद् विभो निजगुणानुगुणं भजन्तः भ्रष्टा भवन्ति बत कष्टमदीर्घदृष्ट्या स्पष्टं वृकासुर उदाहरणं किलास्मिन् शकुनिजः स तु नारदमेकदा त्वरितदोषमपृच्छदधीश्वरं स च दिदेश गिरीशमुपासितुं न तु भवन्तमबन्धुमसाधुषी तपस्तप्त्वा घोरं स खलु कुपितः सप्तमदिने शिरच्छित्वा सद्यः पुरहरमुपस्थाप्य पुरतः अधिक्षुद्रं रौद्रं शिरसि करदानेन निधनं जगन्नादात्वौरे भवति विमुखानां पक्षुबधीः मोक्तारं बन्धमुक्तो हरिणपतिरिव प्राद्वरत्सोदरुद्रं दैत्यात् भीत्यास्मदेवो दिशि दिशि वलते पृष्ठतो दत्तदृष्टिः तूष्णीके सर्वलोके तव पदमधिरोक्षन्दमुद्वीक्ष्य सर्वं दूरादेवाग्रतस्त्वं पटुवटु वपुषा तस्तिषे दानवाय भद्रं ते शागुणेय भ्रमसि किमधुना त्वं पिशाचस्य वाचा सन्देहश्चेन्मदुक्तौ तव किमु न करोष्यङ्गुलीम् अङ्गमौलौ इत्थं त्वद्वाक्यमूढः शिरसि कृतकरः सोपदच्छिन्नपातं भ्रंशोह्येवं परोपासितुरपि च गतिः शूलिनोऽपि त्वमेव भृगुं किल सरस्वती निकटवासिनस्तापसाः त्रिमूर्तिषु समादिशन् अधिगसत्वतां वेदितुम् अयं पुनरनादरात् उदितरुद्धरोषे विदौ हरेऽपि च जिहिंशिषौ गिरिजयादृते त्वाम् अगात् सुप्तं रमाङ्गभुवि पङ्कजलोचनं त्वां विप्रे विनिघ्नदिपदेन मुदोदितस्त्वं सर्वं क्षमस्व मुनिवर्य भवेत् सदा मे त्वत्पादचिह्नमिह भूषणमित्यवादीः निश्चित्य देस्व सुदृढं त्वयि भक्तभावाः सारस्वता मुनिवरा दधिरे विमुक्षं त्वामेवमच्युत पुनश्च्युतिदोषहीनं सत्त्वोचयैकतनुमेव वयं भजाम जगत्सृष्ट्यादौ त्वां निगमनिवहैर्वन्दिभिरिव तुतं विष्णो सच्चित्परमरस निर्द्वैतवपुषं परात्मानं भूमन् पशुपवनिता भाग्यनिवहं परीतापश्रान्ते पवनपुरवासिन् परिभजे सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।